पुष्पाणि समर्पयामि नीलदन्तमहाकाय कल्पान्तधामोपमा भैरवाय नमस्तुभ्यं मधुरां दातुमर्हति भैरवाय नमः सर्वोपचारार्थे गन्धाक्षरपुष्पाणि समर्पयामि भोदीपदेव रूपस्त्वं धर्मसाक्षी अभिज्ञविद्यावत् धर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भवामि तद्देवताभ्यो नमः सर्वोपचारार्थे गन्धाक्षरपुष्पाणि समर्पयामि हरि ओं माद्यौः शान्तिरन्तरिक्षं शान्तिः शान्तिरापः शान्तिरोगरयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुधानिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः मारी हिरण्यगर्भाभ्यां नमः सती पुरन्दराभ्यां नमः माता पितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः देवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतद्धर्मप्रधानदेवताभ्यो नमः श्रीकाशी विश्वेश्वर साम्ब सदाशिवाय नमः श्रीमन्दिराजाय नमः सुमुखश्चैकदन्तश्च कविलोकजकर्णकः लम्बोदरस्य विघ्नो विघ्ननाशो विनायकः